ओम श्री गुरुभ्यो नमः। श्री भवानी शंकराय नमः। श्री मात्रे नमः। जयशंकर सर्वेभ्यः आगतेभ्यः स्वागतम्। सर्वे मिलित्वा सभा प्रारंभ प्रार्थना कुर्मः। सभा प्रारंभ प्रार्थना। ओम दक्षिणास्य समारंभा शंकराचार्य मध्यमा अस्मदाचार्य पर्यंता स्मर्या गुरु परंपरा। श्रुति स्मृति पुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शंकरं लोकशंकरं। शंकरं शंकराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। परिज्ञानाश्रम श्री गुरु शंकर परिज्ञानाश्रम शंकर सद्गुरु केशव वामन कृष्ण पांडुरंग आनंद परिज्ञान गुरु सद्यो जात शंकर सद्गुरु। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। इदानीम् अद्यतनस्य कार्यक्रमस्य शुभारम्भं। कार्यक्रमस्य शीर्षकः अस्ति कलार्पणम्। प्रथमं वैशाली कोप्पिकर भगिनी स्वागतं व्याहरति। ओम श्री गुरुभ्यो नमः। श्री भवानी शंकराय नमः। श्री मात्रे नमः। नमामि सद्गुरुं शान्तं प्रत्यक्ष शिवरूपिणं शिरसा योगपीठस्थं मुक्तिकामार्थसिद्धये। अद्य बेङ्गळूरु नगरस्थानां साधकानां महद्भाग्यं यत् शिवरूपिणः गुरुवर्याः अस्मान् उद्बोधयितुं देवभाषायाः गीर्वाण्याः अस्मिन् कार्यक्रमे उपस्थिताः। तत्त्वरूपिणां गुरुवर्याणां वयं सर्वे गीर्वाणप्रतिष्ठायाः शिक्षकाः अत्र स्वागतं विदद्महे। वस्तुतः व्योमवद्व्याप्तदेहानां गुरुवर्याणाम् आवाहनं कुतः, तथापि रूढिपुरस्सरैः अस्माभिः कर्तव्यमिदम्। अतः पुनश्च गुरुवर्येभ्यः हृत्पूर्वकं स्वागतं निर्वृत्य गीर्वाणप्रतिष्ठायाः वृत्तान्तं निवेदयामि। प्रथमं नूतन शिक्षिकाद्वयस्य परिचयं कारयामि। रश्मि हेम्माडी भगिनी, रश्मि हेम्माडी तथा वैशाली कोप्पिकर अधुना बेङ्गळूरु गीर्वाणप्रतिष्ठायां प्रचलतां वर्गाणां विषये किञ्चित्। प्रतिगुरुवासरं सम्भाषणवर्गः अत्र प्रचलति। भिन्नभिन्नशिक्षकाणां संवादवर्गाः अपि प्रचलन्ति। आराधना साधना धारणा वर्गाः अपि भवन्ति। जून् मासस्य 15 दिनाङ्के नूतन आराधना
गिर्वाणप्रतिष्ठायाः आराधनावर्गस्य नूतनवर्गस्य शुभारम्भः अभवत्। अधुना वर्गस्य आराधनावर्गस्य कृते 5 छात्राः आसन्। गतवर्षे गुरुवर्याणां चातुर्माससमये आगस्ट् मासस्य 6 दिनाङ्के संवादझरी नाम्ना एकदिवसीयं शिबिरम् आयोजितम् आसीत्। 80-संख्यया जनाः तस्मिन् उपस्थिताः आसन्। अत्र सर्वे शिक्षकाः सम्भूय संस्कृतकार्यं चालयन्ति। शिलाल्याम् अपि फर्वरी मासस्य 18 दिनाङ्के शिबिरम् आयोजितम् आसीत्। गुरुवर्याणां 60तमः वर्षः अयं। भक्त्यादरपूर्वकं नाटिकामेकां वयं प्रस्तोतुम् इच्छामः। अत्र उपस्थितेभ्यः सर्वेभ्यः अपि वयं मनसा स्वागतम् आहृत्य गुरुवर्याणाम् अनुमत्या अग्रिमकार्यक्रमसञ्चालनार्थं हिरेवेट् पूर्णिमा भगिन्यै निवेदये। धन्यवादाः। धन्यवादाः वैशाली भगिनी। इदानीं गीतकलानिर्माणसंयोजितां दीपाञ्जलिं प्रदर्शयामः। अस्मिन् दीपे गणपतिस्तुतिः, दीपरचना, असतोमा श्लोकानां समाहारः अस्ति। दीपाञ्जलिः। आनन्देन नमाम गणनायकं मङ्गलदायकम्। आनन्देन नमाम गणनायकं मङ्गलदायकम्। विनायक शिवशंकर सुत पाशांकुशधर प्रथम पूजितं बुद्धिप्रदायक षण्मुख सोदरं वक्रतुंड प्रभुतुंडिराज विभुं शुंड सरल मुनि वंदित सुरवरं सर्वसिद्धिप्रदं पुण्डिततुण्डं पार्वती नंदन भूतगणादिसेवितं कपित्तजम्बो फलसारभक्षितं पुष्कदमनमणिकुण्डलोद्भासितमूषकवाहन चन्द्रशापप्रदं गुणगणमण्डितकीर्तिमखण्डित आश्रितरक्षकमोदकप्रियं ताण्डवनर्तक पद्मलोचनं मङ्गलमूर्तिम् अमितविक्रमं विदण्डध्वंसक विपक्षनाशकं स्वभक्तपोषक सुरवर मुनिवर सकल चराचर पावनकारक स्वदयादायक मनोरथ पूरकं विघ्नविनाशकतं विघ्नविनाशकतं परम कृपाकर भालचंद्रधर भक्तिगानरसपानकरं विषकालनाशकं शत्रुनाशकं सदा जयप्रदं पालनकर त्रिभुवनसुरनायक शम्भुबाल भवजालनाशकं स्मरणमात्रिवर पीडध्वंसकं सप्तलोकेशं नृत्यविशारद झुण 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 झङ्कारनूपुरं कुळ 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 मञ्जुळनादं फुं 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 कटिनागबन्धन लळ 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 ललितकुण्डलं चप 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 न्यस्तसुपादं किणि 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 घण्टानिनादं दण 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 मधुरसुनादं गुं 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 भ्रमरगुञ्जनं खण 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 तालवादनं
धिक् धिक् धिलाङ्ग मृदङ्ग रव मृद् धिमि धिमि धिङ्गिट धद धद धरिकिट धरिकिट सरिगम पद नि निध पम गरि सा सप्त स्वरैः स्वरालापनं कर्णमनोहर मधुर सङ्गीतं तननं तननं नादालापं काहललय गति गद्य पद्य रस काव्य सुमधुरं श्रुत्वा हर्षितं अभयप्रदायक गान विशारदम् अभयमुद्रय शिष्टरक्षकं भक्तजनाश्रयं सुवरदम् आनन्देन नमाम गणनायकं तं मङ्गलदायकम् आनन्देन नमाम। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय हरि ओम् शान्ति शान्ति शान्तिः। अहो सर्वे उत्सुकतया गीतवन्तः। नर्तकीनां नर्तनम् अपि मनोहरम् आसीत् किल। अधुना कलाकाराणां नामानि घोषयामि। गणपतिवन्दना गायिकाः नियति कार्नाड, अश्विनी कुंबळे, मधुरा नागरमठ, श्रीलेखा गोवियस, अदिति अमेंबर, सावित्री गुणवंते, अक्षिता कल्याणपुर, पूर्णिमा कबाड़, शीला नागरकट्टी, डॉक्टर वसंती, निर्मला नाडकर्णी, मराठी भाषायाम् अमृतराय महोदयेन लिखितस्य लास्ट निर्देशिका मराठी भाषायाम् अमृतराय महोदयेन लिखितस्य कटाव इति गीतप्रभेदस्य संस्कृतभाषान्तरं कृतवान् हिरेबेट् अनन्तकृष्णः। निर्देशिका पूर्णिमा कार्नाड। दीपालंकारः नृत्य संयोजनं भवानी नायल। नर्तक्यः भक्ति हट्टंगड़ी, प्रज्ञा बोर्डे, रश्मि कल्याणपुर, अनुपमा तलगेरी, संध्या नायल, सुमन समशी, नलिनी उल्लाल, स्मिता बलजेकर, सुमन कलबाग, नंदिनी कृष्णन। असतो मा सद्गमय गायकाः दिनकर मडिमण्, शालिनी उल्लाल, पुष्पा सोंडूर, रविकला शिरूर, निर्मला पडुकोण, केशव सौरभ, रेवती बलसे, सुनंदा सागर, पुष्पा वकेतूर, शोभा उल्पे, दिनेश एडेरी।
इदानीं भासप्रणीतनाटकाधारितं दूतवाक्यम् इति नाटकं प्रदर्शयामः। एतत् नाटकं बेङ्गलूरुगीर्वाणप्रतिष्ठाविभागः, युवधाराविभागस्य तथा प्रार्थनावर्गस्य सहयोगेन प्रस्तुतिं कुर्वन् अस्ति। अहो, तिष्ठन्तु क्षणमात्रं। सुधा उल्लाल् भगिनी नाटकस्य कथां संक्षिप्तरूपेण आङ्ग्लभाषया श्रावयति। सावधानतया शृणुमः। Jai Shankar. Mahakasa wrote a series of one-act plays called Bhasa Nataka Chakra based on two Mahakavyams, Ramayana and Mahabharata. Today, we present an adapted version of his Dutavakyam depicting just one powerful scene from the Mahabharata. Bhasamuni has used poetic imagery to weave an exciting tapestry of dialogue and action. The war is about to begin. Bhagavan Sri Krishna, as a Duta, carries a last request from the Pandavas to Duryodhana for a peaceful treaty. The scene opens with a town crier announcing the approach of Duryodhana and the Kuru elders for an important meeting to decide upon who should be the Senapati of the Kaurava army. Duryodhana enters ceremoniously, accompanied by his two friends Vaikarna and Varshadeva. Other Kuru elders join them later and the meeting commences. It is unanimously decided that Bhishma Pitama would be the Senapati. Just then, Kanchukiya informs the arrival of Lord Krishna as the Duta or messenger. Duryodhana sees this as an opportunity to humiliate Krishna Bhagavan and commands everyone not to get up when he enters. Duryodhana plans how he himself would remain seated under the pretense of being engrossed in a painting, thus ignoring Krishna's presence. In the Mahabharata, this incident of the painting does not exist. It is a powerful example of the poet's imagination invented to create an effect. The painting depicts the tragic scene in the Kuru court of Draupadi's humiliation by Dushasana, with the Pandavas watching in helpless rage. Shakuni watches the whole scene in wicked glee, while Dronacharya and Bhishma are disgusted. Sri Krishna enters and is shocked to see the picture. He angrily scolds and criticizes Duryodhana for this most unkshatriya behavior. The offending painting is then taken away. Bhagavan delivers his Dutavakyam or peace treaty to Duryodhana. Duryodhana, of course, refuses to cooperate and instead finds in it an opportunity to imprison Lord Krishna. Bhagavan Krishna manifests his Vishwarupa and the Kuru allies fail in their desperate attempts to capture his different forms. Duryodhana finally decides to imprison Bhagavan Krishna himself and marches off to get his weapons. Krishna is furious with him and declares he would kill Duryodhana himself. He summons his Sudarshana Chakra to do the needful. However, Sudarshana gently reminds Bhagavan Krishna that he had taken avatara to kill all the evil people. By killing only Duryodhana, Bhagavan would defeat the purpose. Hence, the war was imperative. Bhagavan Krishna immediately calms down and orders Sudarshana to return. Here, the poet's imagination personifies the divine ayudhas of Lord Krishna and of Garuda.
describing each one in poetic words. They all leave after Sudarshana assures them that Bhagavan is now calm and does not need them. The play concludes with the entry of Dhritarashtra, who appeals to Bhagavan to forgive his evil sons. On that note, you are all now invited to watch the classic play Dutavakyam. नाटकम् ओम नमो भगवते वासुदेवाय। श्री भास प्रणीत भास नाटक चक्रे दूतवाक्यम दूतवाक्यम दूतवाक्यम। जयशंकर पादपायादुपेन्द्रस्य सर्वलोकोत्सवसवः पादपायादुपेन्द्रस्य सर्वलोकोत्सवः सवः व्याविद्धो नमोचिर्येण तनु ताम्रनखे नखे व्याविद्धो नमोचिर्येण तनु ताम्रनखे नखे। एवं आर्यजनान् विज्ञापयामि। शृण्वन्तु शृण्वन्तु। अये खिन्नु खलु एष शब्द एव श्रूयते। अंग पश्यामि। भो भो द्वारपालाः महाराजो दुर्योधनः आज्ञापयति। भवतु विज्ञातं विज्ञातम्। उत्पन्ने धृतराष्ट्राणां संग्रामे पाण्डवैः सह मन्त्रशालां रचयति दासः दुर्योधनाज्ञया। भो भो द्वारपालाः महाराजो दुर्योधनः समाज्ञापयति अद्य सर्वपार्थिवैः सह मन्त्रयितुम् इच्छामि। तद् आहूयतां सर्वे राजानः इति। अरे अयं महाराजो दुर्योधनः अत्रैव अस्ति। श्यामो युवा श्वेतदुकुलकृतोत्तरीयः छत्रचामरसुगन्धिभिः भूषिताङ्गः रत्नाभूषणैः सुशोभायमानः नक्षत्रमध्ये इव पौर्णिमा शशाङ्कः। उद्धूतरोषमिव मे हृदयं सहर्षं प्राप्तं रणोत्सवम् इमं सहसा विचिन्त्य इच्छामि पाण्डवबले वरमातङ्गानां भित्त्वा मुखानि दंष्ट्ररहितानि कर्तुम्। जयतु महाराजः। महाराजाज्ञया समानीतं सर्वराजमण्डलम्। सम्यक् कृतं। गच्छतु इदानीं स्वस्थानं। यदाज्ञापयति महाराजः। आर्यौ वैकर्णवर्षदेवौ अस्ति मम 11 अक्षौहिणी बलसमुदयः। अस्य कः सेनापतिः भवितुम् अर्हति? येषः तु महान् विषयः महाराजा। सर्वैः राजभिः मन्त्रणं कृत्वा निर्धारितव्यम्। सदृशम् एतत् उत्तमः विचारः। आगम्यतां मन्त्रशालाम् एव प्रविशाम।
आचार्य अभिवादये। कृपया एतत् आसनम् आस्यताम्। पितामह अभिवादये। आयुष्मान भव वत्स। कृपया एतत् आसनम् आस्यताम्। मातुल अभिवादये। कृपया एतत् आसनम् आस्यताम्। मित्रकर्ण आवाम् अपि उपविशाव। अस्तु मित्र। भो भोः सर्वक्षत्रियाः ससुखम् आसातां भवन्तः। आर्यौ वैकर्णवर्षदेवौ अस्ति मम 11 अक्षौहिणी सेनासमुदयः। अस्य कः सेनापतिः भवितुम् अर्हति? अत्र भवान् गान्धारराजो वक्षति। अत्र भवान् गङ्गापुत्र भीष्मः एव सेनापतिः भवितुम् अर्हति। आम्, भीष्मपितामहः एव अस्माकं सेनापति भवितुम् अर्हति। अहं सहमतोऽस्मि। भीष्मपितामहः एव सेनापति भवतु। अस्तु अस्तु अस्तु। तथास्तु तथास्तु। महाराज, एष खलु पाण्डवशिबिरात् दौतेन आगतः पुरुषोत्तमः नारायणः। मा तावत्। भो बादरायण, किं किं कंससेवकः दामोदरः तव पुरुषोत्तमः? सः गोपालकः तव पुरुषोत्तमः? अहो, राजसेवकस्य सगर्व दुराचारः। अपध्वंस। प्रसीदतु महाराज, संभ्रमेण समुदाचारो विस्मृतः। अस्तु अस्तु। अनुगृहीतोऽस्मि महाराज। इदानीं प्रसन्नोऽस्मि। एषः कः दूतः प्राप्तः? दूतः प्राप्तः केशवः। उत्तमम् उत्तमं। भो भो राजानः, दौत्येन आगतस्य केशवस्य किं युक्तम्? अर्घ्यप्रदानेन अर्चितव्य केशवः। न मे रोचते। ग्रहणमस्य अत्र हितं पश्यामि। ग्रहणम् उपगते तु वासुभद्रे हृतनयना इव पाण्डवा भवेयुः। गतिमतिरहितेषु पाण्डवेषु क्षितिरखिलापि भवेन्मम शत्रुरहिता। अपि केशवस्य आगमने यदि कोऽपि उत्थास्यति सः 12 नाणकैः दण्ड्यः भविष्यति। तन्मा विस्मरन्तु। मम अनुत्थानस्य को उपायः भवेत्? बादरायण, जेतु महाराजः। आनीयतां सः चित्रपटो ननु यत्र द्रौपदी केशाम्बर अवकर्षणम् आलिखितम्। तस्मिन् एव चित्रपटे दृष्टिविन्यासं कुर्वन् सन् न उत्थास्यामि। अहो, दर्शनीयोऽयं चित्रपटः। एष दुःशासनो द्रौपदीं केशहस्ते गृहीतवान्। एषा खलु द्रौपदी, दुःशासन
परास्पृष्टा सम्भ्रमोत्पुल्ललोचना राहुवक्त्रान्तर्गता चन्द्रलेखेव शोभते। एष दुरात्मा भीमः राजसभायाम् अवमानितां द्रौपदीं दृष्ट्वा क्रोधात् सभास्तम्भं तुलयति। एष युधिष्ठिरः दृष्ट्या एव भीमं सान्त्वयति। एषः इदानीम् अर्जुनः रोषाकुलाक्षः कम्पिताधरोष्ठः तृणाय मत्वा रिपुमण्डलं तत् विनाशयन्निव सर्वराज्ञः शनैः समाकर्षति गाण्डिवज्जाम्। एष युधिष्ठिरः अर्जुनं निवारयति। एतौ नकुलसहदेवौ विगतमरणभीतौ क्रोधाभिभूतौ सिंहमिव मृगबालौ दुःशासनोऽभिप्रयातौ। एषः युधिष्ठिरः कुमारौ उपेत्य निवारयति। अद्य रोषं परित्यजतं नीति अनीतिज्ञौ। एषः गान्धारराजः अक्षान् क्षिपन् सगर्व सुखासीनोऽयं काक्षेण पश्यति द्रुपदराजसुतां रुदन्तीम्। एतौ आचार्यपितामहौ द्रौपदीं दृष्ट्वा लज्जायमानौ अन्तर्हितमुखौ स्थितौ। अहो अस्य वर्णाढ्यता अस्य भावोपपन्नता प्रीतोऽस्मि। को अत्र? महाराज बादरायण आनीयतां सः गोपालकः दूतः। अस्तु महाराज। वयस्य कर्ण प्राप्तः किल अद्य वचनादिह पाण्डवानां दौत्येन दास इव कृष्णमतिः कृष्णः। सखे कर्ण त्वमपि सज्जय कर्णौ श्रोतुं नारी मृदूनि वचनानि युधिष्ठिरस्य। हा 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 हा। अद्य युधिष्ठिरवचनात् अर्जुनमित्रतया च गर्विणं दुर्योधनं प्रति आगतोऽस्मि। इह हि आवासाः पार्थिवानां देवपुरसदृशाश्च ते विस्तीर्णाः शस्त्रशालाः बहुविधशस्त्रसम्पन्नाः विशालगजाश्वशालाश्च ऐश्वर्यं सर्वमेतत् स्वजनपरिभवात् आसन्नविलयं। भो दुष्टवादी गुणद्वेषी शठः स्वजननिर्दयः दुर्योधनो हि मां दृष्ट्वा नैव कार्यं करिष्यति। भोः बादरायण किं प्रवेष्टव्यम्? अथ किं प्रवेष्टुम् अर्हति पद्मनाभः। कथं मां दृष्ट्वा सम्भ्रान्ताः सर्वक्षत्रियाः अलम् अलम् सम्भ्रमेण सुखमासतां भवन्तः। कथं केशवं दृष्ट्वा सम्भ्रान्ताः सर्वक्षत्रियाः अलम् सम्भ्रमेण स्मरणीयः पूर्वम् उक्तः दण्डः ननु अहम् आज्ञप्ता।
भोः दुर्योधन कथमस्ति? साक्षात् प्राप्त एव केशवः। न उत्थास्यामि इति मतिं कृत्वापि आसीनोऽस्मि समाहितः। केशवस्य प्रभावेन चलितोऽस्मि आसनादहम्। अहो बहुमायो अयं दूतः। भो दूत एतत् आसनम् आस्यताम्। आचार्यः आस्यताम्। गाङ्गेय प्रमुखाः राजानः ससुखम् आस्यतां भवन्तः। अहमपि उपविशामि। अहो दर्शनीयोऽयं चित्रपटः। मा तावत् द्रौपदी केशवस्त्राकर्षणम् आलिखितम्। लोके कोऽपि सभासु स्वदोषं दर्शयितुं नेच्छति। दुर्योधनोऽयं तु स्वजन अवमानं स्वपराक्रमं पश्यति। बालिशत्वात् अपनीयताम् एषः चित्रपटः। बादरायण अपनीयतां किल चित्रपटः। भो दूत देवात्मजो युधिष्ठिरः वायुसुत भीमः भ्रातार्जुनो मे इन्द्रपुत्रः तौ अश्विनीसुतौ च ससेवकाः कुशलिनः किल। अथ किं सर्वेपि कुशलिनः गान्धारीपुत्र। भवतः राज्ये शरीरे च कुशलम् अनामयं च पृष्ट्वा विज्ञापयन्ति पाण्डवाः। अनुभूतं महद् दुःखं सम्पूर्ण समय स च। अस्माकम् अपि धर्म्यं यद् दायाद्यं तद् विभज्यताम् इति। कथं दायाद्यम् इति? अहो वने पितृव्यपाण्डुः कृतापराधो दारनिस्पृहः सः परात्मजानां पिता कथं भवेत्? पुराविदं भवन्तं पृच्छामि। विचित्रवीर्यो शयेन विपत्तिं यातः पुनः व्यासेन जातो धृतराष्ट्रः एष ते जनकः कथं राज्यं लभेत? मा भवान्। हे नृप एवं परस्परं विरोध विवर्धनेन शीघ्रं भवेत् कुरुकुलं नाम शेषं। रोषं त्यक्त्वा तत्कर्तुम् अर्हति यद् युधिष्ठिरादयः प्रीत्या वदन्ति। भो दूत न जानाति भवान् राज्य व्यवहारम्। राज्यं नाम राजकुमारैः पराक्रमेण रिपून् जित्वा भुज्यते। न तु याच्यते न तु पुनः दीनाय दीयते। काङ्क्षामस्ति चेत् भूपतित्वम् आप्तुं कुर्वन्तु ते युद्धम्। शान्तिमिच्छन्ति चेत् प्रविशन्तु आश्रमम्। भो दुष्ट अलम बन्धुजने परुषवचनेन यः पुण्यसञ्चयनेन प्राप्य नृपश्रियं सुहृद्बन्धून् वञ्चयेत् सः भवेत् विफलश्रमः। कर्तव्यो भ्रातृषु स्नेहो विस्मर्तव्या गुणेतराः। सम्बन्धो बन्धुभिः श्रेयान् लोकयोरुभयोरपि। भो देवात्मजैः मनुष्याणां
कथं वा बन्धुता भवेत्? पिष्टपेषणम् एतावत् पर्याप्तं। छिद्यतां कथा। प्रसाद्यमानः साम्ना अयं न स्वभावं विमुञ्चति। हन्त संक्षोभयामि एनं वचोभिः परुषाक्षरैः। भोः बन्धुद्वेषी, किं न जानेषि पाण्डवानां बलपराक्रमम्? न जाने। भो गुणद्वेषी, दातुम् अर्हसि मद्वाक्याद् राजार्थं धार्तराष्ट्रज, अन्यथा सागरान्ता भूमिं हरिष्यन्ति हि पाण्डवाः। कथं हरिष्यन्ति हि पाण्डवाः? प्रहरति यदि युद्धे मारुतो भीमरूपी, प्रहरति यदि साक्षात् पार्थरूपेण इन्द्रः। भो परुषवचन दक्षो गोपालक, भवत्वचोभिः नैव दास्ये तृणम् अपि स्वराज्ये। भो कुरुकुल कलङ्कभूत, यशो लुब्ध। भो सुनिर्लज्जो गोपालक, वक्तुम् इच्छसि साधुभिः? गच्छ। किं त्वं मां क्षिपसि? गच्छामि तावत्। गच्छ गच्छ। गच्छामि। तत्पूर्वम् आकर्ण्यतां युधिष्ठिरस्य सन्देशः। अभाष्यः त्वं, भवद्विधैः न भाषे। भो शट बान्धव निस्नेह, काक केकर पिङ्गल, त्वदर्थात् कुरुवंशोऽयम् अचिरात् नाशम् एष्यति। भो भो राजान, गच्छामस्तावत्। कथं गच्छति किल केशव? दुःशासन, दुर्मर्शन, दुर्मुख, दुर्बुद्धे, दुष्टेश्वर, दूतसमुदाचारम् अतिक्रान्तः सः कंसहन्ता केशवः। बध्यतामेषः शीघ्रम्। कथं खलु किल बद्धुकामो मां दुर्योधनः? भवतु, पश्याम तस्य सामर्थ्यम्। ग्लानिर्भवति भारत, अभ्युत्थानम् अधर्मस्य, तदात्मानं सृजाम्यहम्, परित्राणाय साधूनां, विनाशाय च दुष्कृतां, धर्म संस्थापनार्थाय संभवामि युगे युगे। बध्यतामेषः केशवः। अशक्तोऽस्मि। नाहं शक्नोमि केशवं बन्धुं। वयमपि अशक्ताः। कथम अशक्ताः सर्वे? मातुल, बध्यतामेषः केशवः। हला, कथं पराङ्मुखः पतति? भवतु, अहम् एव पाशेन बध्नामि एनम्। सृजसि यदि समन्तात् देवमाया स्वमायाः, प्रहरति यदि वा त्वं दुर्निवारैः सुरास्त्रैः, नरपतिगणमध्ये बध्यसे त्वं मयाद्य। तिष्ठ इदानीं। कथं न दृष्टः केशवः?
अयं केशवः अहो ह्रस्वत्वं केशवस्य तिष्ठ इदानीं कथं न दृष्टः केशवः अयं केशवः अहो दीर्घत्वं केशवस्य कथं न दृष्टः केशवः अयं केशवः सर्वत्र मन्त्रशालायां केशवाः भवन्ति इदानीं किं करिष्ये हा दृष्टम् भो भो राजानः एको एकं केशवं बध्नातु कथं स्वयमेव पाशैः बद्धाः पतन्ति सर्वे साधु भो मायाविन् साधु अहं न त्यजामि मद्बाणजालैः विद्धं रक्तमयं ते गात्रं पश्यन्तु पाण्डुतनयाः भवतु पाण्डवानां कार्यमहम् एव करिष्यामि भोः सुदर्शन इतस्तावत् एष भोः श्रुत्वा वाणीं भगवतः महत्कारुण्यात् धावन् आगतोऽस्मि भित्त्वा सलिलदौघम् कस्मिन् खलु प्रकुपितः राजीवलोचनः कस्याद्य शिरसि मया शौर्यं प्रदर्शितव्यम् जयतु भगवान् नारायणः भोः सुदर्शन इतस् अप्रतिहत पराक्रमो भव अनुगृहीतोऽस्मि दिष्ट्या भवान् कर्मकाले प्राप्तः कथं कर्मकाल इति आज्ञापयतु भगवान् आज्ञापयतु किम्मेरुकन्दरकुलं परिवर्तयामि संक्षोभयामि सकलं मकरालयं वा नक्षत्रवंशमखिलं भुवि पातयामि नाशक्यमस्ति मम देव तव प्रसादात् भोः सुदर्शन इतस्तावत् भो दुर्योधन यदि लवणजलं वा कंदरं वा गिरीनां ग्रहगणचरितं वा वायुमार्गे प्रयासि मम भुजबल योग प्राप्त संजात वेगं भवतु चपल चक्रं काल चक्रं तवाद्य भो दुर्योधन घातक तिष्ठ तिष्ठ प्रसीदतु भगवान् नारायणः महिभारापनयनं कर्तुं जातस्य भूतले अस्मिन्नेव गते देव ननु स्यात् विफलः श्रमः सुदर्शन रोषात्
समुदाचारो नावेक्षितः। गम्यतां स्वनिलयम् एव। यदा ज्ञापयति भगवान् नारायणः यावत् गच्छामि अये एतद् भगवदायुधवरं शार्ङ्गं प्राप्तम्। तनु मृदुललितांगं स्त्री स्वभावोपपन्नं हरिकरधृतमध्यं शत्रुसङ्घेककालः कनकखचितपृष्ठ भाति कृष्णस्य पार्श्वे नवसलिलदपार्श्वे चारुविद्युल्यते इव। भो शार्ङ्ग प्रशान्तरोषो भगवान् नारायणः गम्यतां स्वनिलयमेव। हन्त निवृत्तः यावत् गच्छामि अये इयं श्रीमन्नारायणस्य गदा कौमुदकी प्राप्ता। मणिकनकविचित्रा चित्रमालोत्तरीया सुररिपुगणगात्र ध्वंसने जाततृष्णः गिरिवरतटरूपा दुर्निवारार्तिवीर्या व्रजति नभसि शीघ्रं मेघवृन्दानुयात्रा। हे कौमोदकी प्रशान्तरोषो भगवान् नारायणः हन्त निवृत्ता यावत् गच्छामि अये अयं श्रीमन्नारायणस्य शङ्खः पाञ्चजन्यः प्राप्तः। पूर्णेन्दुकुन्दकुमुदोदरहारगौरो नारायण आनन सरोजकृता प्रसादः यस्य स्वनं प्रलयसागर घोषतुल्यं गर्भानि शम्य निपतत्य सुराङ्गनानाम्। हे पाञ्चजन्य प्रशान्तरोषो भगवान् गम्यतां स्वनिलयमेव। हन्त निवृत्तः अये अयं श्रीमन्नारायणस्य खड्ग नन्दकः प्राप्तः। वनिता विग्रहो युद्धे महासुरभयङ्करः प्रयाति गगने शीघ्रं महावुल्का इव विभाति अयम्। हे नन्दक प्रशान्तरोषो भगवान् नारायणः गम्यतां स्वनिलयमेव। हन्त निवृत्तः यावत् गच्छामि अये एतानि भगवत् आयुधवराणि। सोऽयं नन्दकाख्यः खड्गः रवितेजम्लानकृत्तीक्ष्णः। सा इयं कौमोदकी या दृढसुरवक्ष स्थलनिभञ्जन निपुणा। सा एषा शार्ङ्गाभिधाना मेघगर्जन ठङ्कारयुता धनुर्लता। सोऽयं महासुनादः शर्वरीशशुक्लः शङ्खराजः पाञ्चजन्यः। हे शार्ङ्ग कौमोदकी पाञ्चजन्यः दैत्यान्तकृन्नन्दक शत्रुवह्ने। प्रशान्तरोषो भगवान् मुरारिः स्वस्थानमेव अत्र हि गच्छतावत्। हन्त निवृत्ताः यावत् गच्छामि अये अत्युद्भूतोः वायुः। अतितपति आदित्यः
पर्वताः वृक्षाः पर्वताः क्षुब्धाः सागराः पतिताः वृक्षाः भ्रान्ताः मेघाः प्रच्छन्ना वासुकी प्रभृतय भुजङ्गेश्वराः किन्नु खलु इदम् अये अयं भगवतः वाहनं गरुडः प्राप्तः हे काश्यप प्रिय सुत गरुड प्रशांत रोषो भगवान् देवदेवेशः गम्यतां स्वनिलयमेव हन्त निवृत्तः यावदहमपि कान्तां मेरुगुहामेव यास्यामि यावत् अहमपि पाण्डवशिबिरम् एव यास्यामि। न खलु गन्तव्यम् न खलु गन्तव्यम्। अये वृद्धराजस्वरैव भो भो राजन् एष स्थितोऽस्मि। क्व नु खलु भगवान् नारायणः क्व नु खलु भगवान् देवकीनन्दनः क्व नु खलु भगवान् पाण्डवश्रेयस्करः क्व नु खलु भगवान् विप्रप्रियः। मम पुत्रापराधात् तु श्राङ्गपाणे तवाधुना एतन्मे त्रिदशाध्यक्षः तव पादयोः पतितं शिरः। हा धिक् पतितोऽत्र भवान् उत्तिष्ठ उत्तिष्ठ। अनुग्रहीतोऽस्मि भगवन् इदमर्घ्यं च प्रतिगृह्यताम्। सर्वं गृह्णामि। किं ते भूय प्रियम् उपहरामि। यदि मे भगवान् प्रसन्नः किमतः परमिच्छामि। गच्छतु भवान् पुनर्दर्शनाय। यदा ज्ञापयति भगवान् नारायणः इमां सागरपर्यन्तां हिमवद्विन्द्यकुण्डला महिमेकातपत्राङ्कां राजसिंहः प्रशस्तुनः राजसिंहः प्रशस्तुनः। नाटकं तु बहु हृदयङ्गमम् आसीत् खलु। सर्वे उत्तमरीत्या अभिनयं कृतवन्तः। इदानीम् अहं पात्रपरिचयं तथा अन्यकलाकाराणां परिचयं कारयामि। कलाकाराः सूत्रधारः तारा बलवಳ್ಳಿ, काञ्चुकीयः रश्मि चंद्रगिरी, वैकर्णः सरस्वती,
वर्षदेवः दीप्ति करम्बार, भीष्मः श्यामला हेब्ळे, क्षत्रियः कविता तग्गर्सी, द्रोणाचार्यः राधिका निरोडी, शकुनिः विजयलक्ष्मी रामकृष्णन्, कर्णः मोहन उल्लाल, धृतराष्ट्रः उमासवूर, सेवकः अस्मिता कल्याणपुर। विश्वरूप कृष्णः कामाक्षी बैंदूर, सहायिकाः जयती नायर, अक्षता राव, सान्वी करम्बार, अमृता राव, शांगः रिया होसंगडी, पांचजन्यः अवनी त्रिकनाड, नंदकः ऋतु बोर्डे, कौमोदकी प्रत्यक्षा हट्टिकुदूर, गरुडः ऋत्विकः, बालकृष्णाः संवित करम्बार, धृति बैलोर, आहना यल्लोर, पार्थ तोरसे, प्रणिका हट्टिकुदूर, प्राप्ति हट्टिकुदूर। कौरवाः प्रथमेश अ मेंबर, जितेश अ मेंबर, मेधा सौकूर, शोभा तग्गर्सी। जवनिका धारिण्यः गीता गुलवाड़ी, रश्मि हेम्माड़ी, नियति कार्नाड, शांभवी बीजूर। चित्रपटे कलाकाराः द्रौपदी अस्मिता कल्याणपुर, भीमः दीपिका सौरभ, नकुलः जयती नायल, सहदेवः सान्वी करम्बार, अर्जुनः अमृता राव, दुःशासनः शोभा तग्गर्सी, युधिष्ठिरः प्रथमेश अ मेंबर, द्रोणाचार्यः तारा बलवल्ली, भीष्मः अक्षता राव, शकुनिः उमात्रासी। छद्ममुखानां तथा रंगपरिकराणां निर्मातरः मास्क्स एंड प्रॉप्स, रवि बसरूल, माया किलपाड़ी, मोनिशा कल्याणपुर, उषा राव, ऐश्वर्या बीजूर, प्रथमेश अ मेंबर, सुधा कार्नाड। कलाकृतीनां रचयित्र्यः सुधा उल्लाल, सा संसूचिका अपि अस्ति, सुधा उल्लाल भगिनी, सुधा कार्नाड, तृप्ति बंटवाल। संगीतगणस्य सदस्याः गायकः तथा संवादिनी वादकः वेदमूर्ति बड्डुकुळी राधाकृष्ण भट्ट, तबला वादकः शिवराम नाडकर्णी, वेणुवादकः दीपक बैंदूर, शंखनादः सत्येंद्र सौरभ, तालवादनम अर्चना कुमटा। रूप सज्जा गणः मेकअप टीम रूपा नाडकर्णी, मीरा बलसावर,
सुवर्णा पंडित, जयती नायल, सुनेत्रा नागरकट्टी, रवि बसरूर, आनंद किलपाड़ी, माया किलपाड़ी, ऐश्वर्या बिजूर, उन्नति चंद्रगिरी कामत। वेशभूषा पर्यवेक्षणम, जयती नायल। अस्मिता कल्याणपुर, ध्वनिवर्धक व्यवस्था सत्येंद्र सौरभ, अनिरुद्ध बलजेकर। स्वयं सेवकाः निहारिका कुंबले, सचिन करंबार, अभिजीत कबाड़, सचिन कालतोड़, अन्ये अपि बहु सहायं कृतवन्तः। अनुपमा चंदावर, सुदर्शनः, भवानी नायल, दुर्योधनः, सुचित्रा कल्याणपुर, श्रीकृष्णः साधना कायकिणी। कंठदान कलाकाराः वॉइस ओवर आर्टिस्ट पूर्णिमा कार्नाड, सुदर्शनः, ललित नारायण कश्यप, दुर्योधनः, पूर्णिमा हिरेबेट, कृष्णः। नाटकस्य निर्देशिका साधना कायकिणी, साहाय्यं सुनेत्रा नागरकट्टी। भासकवेः मूलनाटकस्य लघुकरणं तथा सरलीकरणम् अस्माकं ज्येष्ठा अध्यापिका उदया माधवी। परिष्करण कार्ये सहायकः अनन्तकृष्णः हिरेबेट। अस्माकं परमपूज्य गुरुवर्याणां चरणकमलयोः एषः कार्यक्रमः श्रद्धा भक्ति कृतज्ञतापूर्वकः समर्पितः। इदानीं वन्दनार्पणं तथा क्षमायाचनां कर्तुं रश्मि हेम्माडी भगिनीं निवेदयामि। जय शंकर। अस्माकं परम पूज्य श्री श्री सद्योजात शंकराश्रम गुरुवर्याः अस्मद् बेंगलुरु गीर्वाण प्रतिष्ठायाः सांस्कृतिक कार्यक्रमे उपस्थाय अस्मान् प्रोत्साहितवन्तः, अपि च कार्यक्रमस्य शोभां वर्धितवन्तः। अस्मभ्यं शुभाशीषः प्रदाय अस्मान् धन्यान् कृतवन्तश्च। अतः सर्वप्रथमं परमपूज्य गुरुवर्येभ्यः कोटि धन्यवादान् समर्पयामः। आनन्दाश्रमसभागृहे अद्यतनकार्यक्रमः बहुजनानां साहाय्येन एव आयोजितः। तस्य सफलताप्राप्त्यर्थं साहाय्यं कृतवद्भ्यः सर्वेभ्यः वयं कृतज्ञाः स्मः।
अस्माकं मठस्य वैवाटदारः श्री साईनाथ सवकूर महोदयाय अपि च स्थानीयसभाध्यक्षः श्री शिरूर चैतन्य महोदयाय तस्य गणाय च धन्यवादान् अर्पयामः। समुचिते समये अस्मभ्यं रूपसज्जापरिकरणान् इत्युक्ते मेकअप किट प्रदाय साहाय्यं कृतवत्यै केनरा यूनियन संस्थायै अपि भूरि धन्यवादाः। सर्वेभ्यः उत्साहेन कार्यं कृतवद्भ्यः स्वयंसेवकेभ्यः अपि धन्यवादाः अर्पयन्ते। अत्र आगतान् सर्वसंस्कृतप्रेमिणः वयं कथं विस्मरेम? भवद्भ्यः सर्वेभ्यः तु विशेषधन्यवादाः। सर्वैः सेवारूपेण कृतं कार्यम् अस्माकं परमादरणीयानां गुरुवर्याणां चरणकमलयोः समर्पयामः। धन्यवादः। इदानीं क्षमायाचना। पितुः शतगुणा माता गौरवे चेति निश्चितं, मातुः शतगुणः पूज्यो ज्ञानदाता गुरुः प्रभो इति सावित्री उपाख्याने वर्तते। अस्माकं कृते माता पिता गुरुः सर्वं भवन्तः एव। माता यथा वत्सेषु क्षमाशीलाः तथैव भवन्तः अपि अस्मासु क्षमाशीलाः सन्ति इति जानीमः। परं क्षमायाचनां विना औदत्यं वर्धेत, अतः क्षमायाचनाम् अपि आवश्यकी। अस्माभिः ज्ञात्वा अज्ञात्वा याः काः अपि त्रुटयः घटिताः स्युः ताः सर्वाः उदारचेतोभिः भवद्भिः क्षन्तव्याः। अग्रे अस्माभिः त्रुटयः न भूयन्ताम् इति वयम् अवश्यं प्रयत्नं करवाम। भाविनी काले अस्माकं कार्यक्रमाः दोषरहिताः भवेयुः इति भवद्भिः आशीषः दीयन्ताम् इति गीर्वाणप्रतिष्ठापरिवारः विनम्रतया प्रार्थयति। अपराधो भवत्येव सेवकस्य पदे पदे, कोपरः सहते लोके केवलं मातरं विना। धन्यवादः। अधुना सर्वे मिलित्वा सभासमाप्ति प्रार्थनां कुर्मः वा? ॐ नन्दन्तु साधका सर्वे विनश्यन्तु विदूषकाः, अवस्था शाम्भवी मेस्तु प्रसन्नोऽस्तु गुरुः सदा। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखमाप्नुयात्। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमः पार्वतीपतये। हर हर महादेव।